सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ब्रह्मलक्षणविचारः अत्र विव्रियते। ब्रह्मणः जगज्जन्मस्थितिलयकारणत्वं तटस्थलक्षणम् उपादाय अत्र विचार्यते। अस्मिन् विषये एका श्रुतिः अस्ति, यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यं प्रयन्ति अभिसंविशन्ति इति। नाम यस्मात् जगत् उत्पत्तिः स्थितिः तथा यस्मिन् जगल्लयः भवति तदेव ब्रह्म इति। एतत् ब्रह्मलक्षणविषये मतद्वयम् अस्ति। तत्र प्रथमं वेदान्तकौमुदीकाराः रामाद्वयाचार्याः तथा अन्य आचार्याः एतस्मिन् विषये स्वमतं प्रतिपादयन्ति। प्रथमं तत्र जन्मादिषु एकैकं प्रति कारणत्वं लक्षणम् इति रामाद्वयाचार्याः प्रतिपादयन्ति। तथा जगज्जन्मादि त्रितयं प्रति कारणं लक्षणम् इति अन्य आचार्याः प्रतिपादयन्ति। तत्र तावत् प्रथमं अधुना अस्माभिः दृश्यते। वेदान्तकौमुदीकाराः वदन्ति जन्मादिषु एकैकं प्रति कारणत्वं लक्षणं ब्रह्मणः एकैकं कारणम् अपि अनन्यगामित्वात् लक्षणं भवितुम् अर्हति। नाम जगतः जन्म, जगतः स्थितिः तथा जगतः लयः इति त्रयाणामपि ब्रह्म कारणं तु अस्ति एव। किन्तु एतत् लक्षणत्रयम् एव परस्पर निरपेक्ष कारणं भवितुम् अर्हति। यदि ब्रह्मणः जगत् जन्म कारणत्वं, जगत् स्थिति कारणत्वं तथा जगत् लय कारणत्वम् इति पृथक् पृथक्तया उच्यते, प्रत्येकं भिन्न भिन्न लक्षणं क्रियते, तथापि लक्षणं निर्दुष्टमेव। अतः तथा उच्यते तर्हि अपि साधु एव। तस्य कृते स्वमतपुष्टये ते ब्रह्मसूत्रस्य तथा श्रुतिप्रामाण्यम् अपि ददति। तत्र प्रथमं ब्रह्मसूत्रं वर्तते अत्ताचराचरग्रहणात्। अत्र सः अत्ता नाम ब्रह्म अत्ता संहारकर्ता इति अर्थः। तथा कठोपनिषदः श्रुति यस्य ब्रह्म च क्षत्रं च उभे भवतः ओदनः मृत्युर्यस्योपसेचनं क इत्था वेद यत्र सः। अत्र ब्रह्म नाम ब्राह्मणः तथा क्षत्रं नाम क्षत्रियः, उभावपि ओदनः नाम भोग्यः। तौ उभौ अपि भोग्यौ चेत् तयोः कश्चन भोक्ता स्यात्, सः भोक्ता ब्रह्म परमात्मा इति आचार्याणां मतं। तर्हि ब्रह्म च क्षत्रं च इति पदाभ्याम् उपलक्षणेन सर्वं चराचरं ग्राह्यं। तस्य चराचरस्य संहर्ता ब्रह्म। तथा मृत्युः यस्य उपसेचनं नाम मृत्युः अस्य साधनमस्ति, सः मृत्युः अपि अनेन ब्रह्मणा भुज्यते। अतः भोज्यत्वम् इति पदार्थस्य विनाशित्वम् इति अर्थः। मृत्युर्यस्योपसेचनम् इति श्रुतिवचनेन चराचरस्य संहर्तव्यं परमात्मनि नाम ब्रह्मणि एव सम्भवति इति अर्थः। अतः स एव अत्ता इति उक्तम्। अस्मिन् ब्रह्मसूत्रे तथा श्रुतौ केवलम् एकं लक्षणं दत्तम्। अतः प्रत्येकं भिन्नतया ब्रह्मणः लक्षणं भवितुमर्हति इति कौमुदीकाराः रामद्वयाचार्याः वदन्ति। अधुना द्वितीयं लक्षणं समुदीतलक्षणं। केचन आचार्याः वेदान्तिनः वदन्ति जगज्जन्मादि त्रितयं प्रति कारणत्वं लक्षणं। प्रत्येकं भिन्नमिति उच्यते चेत् दोषः आपतति। कः सः दोषः? उच्यते जगत्कारणत्वं, स्थितिकारणत्वं वा निमित्तकारणस्य अपि भवति। यदि प्रत्येकं कारणं स्वीक्रियते
चेत् ब्रह्मणि अभिन्ननिमित्तकारणं न सिद्ध्यति तस्य व्यवस्थायै समुदितलक्षणं भवेत्। यदेव उपादानं तदेव निमित्तम् इति इष्टम् अस्माकम्। उदाहरणार्थं घटोपादानमृदि घटलयकारणत्वमस्ति, काले स्थितिलयकारणत्वम् अस्ति, कुलाले घटोत्पत्तिकारणत्वम् अस्ति, न तथा ब्रह्मणि वक्तुं शक्यम्। तस्मात् जगज्जन्मादि त्रितयं प्रति कारणत्वम् इति लक्षणं स्यात् इति अन्ये आचार्याः वदन्ति। हरिः ओम्।